अचिन्त्य अव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। सूत सूत महाप्राज्ञ निगमागम पारग गुरुस्वरूपम् अस्माकं ब्रूहि सर्वमलापहम्। यस्य श्रवणमात्रेण देही दुःखात् विमुच्यते येन मार्गेण मुनयः सर्वज्ञत्वं प्रपेदिरे। यत्प्राप्य न पुनः याति नरः संसारबन्धनं तथाविधं परं तत्त्वं वक्तव्यम् अधुना त्वया। गुह्यात् गुह्यतमं सारं गुरुगीता विशेषतः त्वत् प्रसादात् च श्रोतव्या तत्सर्वं ब्रूहि सूत नः। इति सम्प्रार्थितः सूतो मुनिसङ्घैः मुहुः मुहुः कुतूहलेन महता प्रोवाच मधुरं वचः। सूत उवाच शृणुध्वं मुनयः सर्वे श्रद्धया परया मुदा वदामि भवरोगघ्नीं गीतां मातृस्वरूपिणीम्। पुरा कैलासशिखरे सिद्धगन्धर्वसेविते तत्र कल्पलता पुष्पमन्दिरे अत्यन्तसुन्दरे व्याघ्राजिने समासीनं शुकादिमुनिवन्दितं बोधयन्तं परं तत्त्वं मध्ये मुनिगणं क्वचित् प्रणम्र वदन शश्वत् नमस्कुर्वन्तम् आदरात् दृष्ट्वा विस्मयम् आपन्ना पार्वती परिपृच्छति